ङ्गं गणपतये नमः अष्टक श्रीगणेश श्री श्रीगणेशाय नमः नारदवाच प्रणम्य शिरसा देव गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्यं वायुकामार्थसिद्धये प्रथमं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रचतुर्थकङ्गम्बोदरं च षष्टं विकटमेव च सप्तमं विघ्नराजेन्द्रं तथाष्टकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि तानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नवयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिनि जपेद् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्रसंशयः अष्टभ्यब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वान् गणेशस्य प्रसादतः ఇది నారద పురాణే గణేశ స్తోత్రం సంపూర్ణం